स्वागतं शुभ स्वागतं सर्वेभ्यः छात्रेभ्यः प्रियं स्वागतं। छात्राः अद्य वयम् अष्टम्यां कक्षायां पुनरावृत्तिं सम्पादयामः। पुनरावृत्तौ प्रथमः पाठः अस्ति सुभाषितानि। My dear students, welcome to the online classes. In today's class we are going to have the revision of the first chapter in consultation as accordance with the PT2 examination pattern. As I have told you, the Paryaya Padani, Viloma Padani, your pattern is here. Paryaya Padam, Viloma Padam, Varna Vibhajanam, Sandhayaha, Pratyayaha, Prashna Nirmanam, Kriyapadalekanam, Sankhyaha, Prashnottarani. एतत् अनुसारेण अद्य वयं पुनरावृत्तिं सम्पादयामः. This will be in the discussion. We will be having the conversation in between of the questions and answers. प्रथमः पाठः सुभाषितानि. गुणा गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः सुस्वादुतोयाः प्रभवन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः. पुनः एकवारं पठामि. गुणा गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः सुस्वादुतोयाः प्रभवन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः. प्रथमं तावत् पर्यायपदम्. आशुतोष यादव, तोयः इत्यस्य पर्यायपदं किम्? तोयः इत्यस्य पर्यायपदं किम्? आशुतोष? Yes, sir. I don't know, sir. न जानाति. ध्रुवकुमारः जानाति वा? ध्रुवकुमार न जानाति. अजय? नास्ति. Don't know, sir. नास्ति. पवनकुमारः? Sir, jalam. जलं. तोयः पश्यन्तु. सुस्वादु तोयाः. तोयः इत्यस्य पर्यायपदं जलं, सलिलम्, उदकम्, आपः, नीरम् इत्यादीनि पर्यायपदानि भवन्ति. समीचीनं. नेक्स्ट घनश्यामः. नदी इत्यस्य पर्यायपदं किम्? Sarita. सरित्. तटिनी. अतीव शोभनं. तरंगिणी, तटिनी, सरित्. वेरी ब्यूटिफुल मैन. वेरी गुड. उत्तमम्. अनन्तरं विजयसिंहः. समुद्रः इत्यस्य पर्यायपदं किम्? विजयसिंह. समुद्र इत्यस्य पर्यायपदं किम्? वेरी इजी मैन. लक्ष्मी. समुद्र इत्यस्य पर्यायपदं पृथ्वी. पृथ्वी अपि न जानाति. समर्थ? सर कः? कः? समर्थः वदतु. सर सागर. सागरः, समुद्रः, जलधिः, उदधिः इत्यादीनि पर्यायपदानि सन्ति. समीचीनं. नेक्स्ट पीहु. गुणाः इत्यस्य विलोमपदं किम्? अवगुण. अवगुणः. गुणः इत्यस्य विलोमपदम् अस्मिन् श्लोके किं प्रयुक्तम्? गुणः निर्गुण. निर्गुणः, अवगुणः. अस्मिन् श्लोके किं प्रयुक्तम्? Nirguna. नास्ति. Nirguna. नास्ति. गुणः इत्यस्य विलोमपदं दोषः. गुणाः दोषाः इति अस्ति.
समीचीनम्। अनन्तरं निर्गुणम् इत्यस्य विलोमपदं किम्? Ashutosh, please get in this. Abhinav Sheri is waiting. You are the co-host. Yes, sir. निर्गुणम् इत्यस्य विलोमपदं किम्? निर्गुणम् Sir, Gunam. Sir, Gunam. गुणज्ञः गुणज्ञः निर्गुणं समीचीनम्। अनन्तरं सन्धिं पश्यामः। कः वदति? सचिन यादव। भवन्त्यपेयाः इत्यत्र कः सन्धिः? Sir, Bhavant अधिकम उपेया. अशुद्धम् अशुद्धम्. Revision is very much needed. Okay. Yes, who can answer this? भवन्त्यपेयाः. Sir, bhavanta adhikam upeyaha. भवन्ति अशुद्धम्. अपेया. शोभन अशुद्धम्. Sir, bhavata adhikam upeya. भवन्ति अपेया. That is correct, Pihu. Bhavanti adhikam apeyaः, not upeyaः. All of you are telling upeyaः. अपेयाः. भवन्ति अधिकम् अपेयाः भवन्त्यपेयाः. समीचीनम्. कः सन्धिः? यण् सन्धिः. भवन्ति in place of e ya it is becoming evam. Next question to Akarsh. Yes. गुणागुणज्ञेषु अत्र कथं सन्धिच्छेदः? गुणागुणज्ञेषु don't know? I think yesterday's class I have explained you. गुणागुणज्ञेषु. Who can anybody give the answer? कः उत्तरं ददाति? अत्र गुणाः अधिकं गुणज्ञेषु. उत्तमम् उत्तमम्. गुणाः अधिकं गुणज्ञेषु. गुणागुणज्ञेषु विसर्गस्य लोपः. विसर्ग is eliminated. Very good. Next, ध्रुवकुमारः. गुणा भवन्ति अत्र कथं सन्धिः? सन्धिच्छेदं सम्पादयतु. गुणाः अधिकं भवन्ति. गुणाः अधिकं भवन्ति. वेरी गुड. अत्रापि विसर्गस्य लोपः अस्ति. अस्तु. आशुतोष. Yes, sir. I will have two questions. First you अत्र संयोगः अस्ति. संयोगस्य विभागं करोतु. Yes, sir. Sir, समुद्र समुद्र प्लस मासादः. समुद्रमासाद्य. समुद्रम् अधिकम् आसाद. समुद्रम् अधिकम् आसाद्य. वेरी गुड. आसाद्य इत्यत्र कः प्रत्ययः? आसाद्य कः प्रत्ययः? आद्य प्रकृति प्रत्ययं वदत. आसाद्य. सर लेप् प्रत्यय. वेरी ब्यूटिफुल. कः वदति? सचिनः नास्ति, आकर्षः. कथं प्रकृतिः कथं? पठतु. पठितुम् इति अस्ति. पठ् इति धातुः तुमुन् इति प्रत्ययः भवति. अत्र कथं प्रकृति प्रत्ययः?
Which is the upasarga here? Lep pratyaya, sir. Lep pratyaya. How? Which is the upasarga? Which is the dhatu? Sir, as dhatu. As dhatu. As dhatu. Nasti. आस् धातु आ इति उपसर्गः धातुः सात् साधयति साध इति धातुः ल्यप् प्रत्ययः. Got it, Ashutosh? Yes, sir. Yes. Anantaram. Ajay Patil. Ajay, are you there? Yes, sir. अत्र नद्यः इत्यस्य वर्णविच्छेदं करोतु भो. नद्यः. सर न अधिकम अ Ashutosh, Pihu is waiting. अधिकम See? अ. Yes. न अधिकम न अधिकम अ अधिकम न अधिकम अ बिंदु बिंदु. ओ नास्ति. अभिनव शेरी वदतु भो नद्यः इत्यस्य वर्णविच्छेदम्. Lakshmi, can you tell? नद्यः. Sir, select. She is trying. Let her try. न प्लस सह. Yes, it is. Prithvi, can you try? Nadyah varnavichedam. Nasti? Yes, Shobhan. Bhavan eva vadatu. Sir, in plus a plus da plus aha. पुनः एकवारं. Can I tell? वदतु वदतु. Sir, न हलन्त प्लस अ प्लस द हलन्त प्लस य हलन्त प्लस अ. पुनरेकवारं. न हलन्त प्लस अ प्लस द हलन्त प्लस य हलन्त प्लस अह. उत्तम उत्तम समीचीनं. तत्र नद्यः द प्लस य द्य, that is समीचीनम्. Ashutosh, somebody is still in lobby. Shreyanshi is there in the lobby. Get him inside. Astu. Idanim. Sir, I had some internet problems. Can you tell what did you do just before this? No, just we are discussing this one only, Varna Vicheda. That's all. And before that we discussed about the Sandhis. Yes. Agre Chalamaha. Yes. प्रश्नं पृच्छामि. सचिन्, सचिनस्य प्रश्नः. Yes, sir. निर्गुणं प्राप्य के दोषाः भवन्ति? निर्गुणं प्राप्य के दोषाः भवन्ति? निर्गुणं प्राप्य के दोषाः भवन्ति? सर भवन्ति दोषाः. के भवन्ति? गुण सर. गुणाः. उत्तरं गुणाः. In the exam it will come like this. निर्गुणं प्राप्य के दोषाः भवन्ति. Options will be नद्यः, भवन्त्यपेयाः, गुणाः. Then you have to choose the right answer as गुणाः. एवम्. अनन्तरं वयं द्वितीयं श्लोकं प्रति चलामः. Sir, can you explain this shloka, sir? गुणाः गुणग्नेषु गुणाः भवन्ति. गुणाः, the good qualities which you have, they will be recognized as good qualities if the person in front of you is the person who knows the values of the good qualities. One who knows the good values of good qualities can identify your good qualities. Te means those good qualities. Nirgunam prapya.
if they are meeting with the person one who doesn't know the values of the good qualities, they will become the mistakes. Your good qualities also become mistakes when you meet with the wrong person. Is it? If you are studying, if one who knows the values of studies, he will encourage you to study. And if you meet a somebody who doesn't know the values of studying, he will tell, "Arey पढ़ के कौन सुधरा है?" Is it? They will be Yes, sir. defaming you. They will make that पढ़ना भी दोष हो जाता है. He will tell, "अरे," if somebody is not interested, he will tell, "पढ़ पढ़ के क्या बनोगे?" Is it? So like that, Yes, sir. the example is given here, wonderful example. Suswadu toyaha. Suswadu means very tasty, ruchikaram. The water which is very tasty, prabhavanti nadyaha. It flows in the river, prabhavanti. It gets birth from the river. But the same water, samudram asadya, after meeting the ocean, bhavanti apeyaha. It is not good to even to drink. Water is more in the ocean, and the same water which was flowing in the river, when it flows in the river, it is very tasty. But once it meets the ocean, the water is of no use. You Salt. cannot drink it. Like that, you are like a water. So if you meet the river, your taste will be doubled. If you meet the ocean, you will lose your sweetness and you will get the salty. Is it clear, Yes. Ashutosh? Yes, sir. Thank you, sir. द्वितीयः श्लोकः साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनां. पुनः पठामि. साहित्यसङ्गीतकलाविहीनः साक्षात् पशुः पुच्छविषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनाम्. इदानीम् अहं प्रथमं तावत् पर्यायपदेन आरम्भं करोमि. प्रथमः प्रश्नः, पिहु. Yes, sir. इदानीं तृणम् इत्यस्य पर्यायपदं किम्? तृणम्. Trunam. It is the same in Hindi. घास. घासः. तृणं नाम घासः. समीचीनं. नेक्स्ट आशुतोष. Yes, sir. पुच्छम् इत्यस्य पर्यायपदं किम्? Sir, पूंछ. पुञ्छ. संस्कृते किं वदामः? पुच्छम्. If you don't know, please, when some difficult words are coming, please note down, because exam is there. Next week, it will help you a lot. Pucham. Yes. Can anybody tell? Don't know? Please note down. Langulam. Pucham. Langulam. Next. Sir, langulam. Langulam. Yes, sir. Next. Akarsh. Yes, sir. Pashuhu इत्यस्य पर्यायपदं किम्? प्राणी. प्राणिः. समीचीनं. पशुः प्राणिः. इदानीं विलोमपदं पृच्छामि. घनश्यामः. विलोमपदं वदतु. सौभाग्यम् इत्यस्य विलोमपदं किम्? दुर्भाग्यम. दौर्भाग्यं. समीचीनं. सौभाग्यं दौर्भाग्यं. ध्रुवकुमारः. विहीनः इत्यस्य विलोमपदं किम्? विहीनः इत्यस्य विलोमपदं किम्?
हीनः नास्ति विहीनः इत्यस्य विलोमपदम् विहीनः मीन्स not having nobody Sir, अविहीन नास्ति सहितः सर सहितः विहीनः सहितः युक्तः इत्यपि वदामः सहितः अथवा युक्तः कलाविहीनः कलायुक्तः कलासहितः इति कलापूर्णः इत्यपि वदामः अनन्तरं कः अस्ति पवनकुमारः तृणम् इत्यस्य वर्णविभजनं करोतु पवन इट्स नॉट so easy Yes, sir. in the exam also many of you will make mistake here trunam pavan सर त अधिकम रु अधिकम न अधिकम सर very good correct many will go for ta adhikam refa adhikam u that is wrong okay ta adhikam ru you have to make it ha samichinam इदानीं सन्धिच्छेदं पृच्छामि आकर्षः तद्भागधेयं सन्धिच्छेदं करोतु तत् अधिकं भागः तत् अधिकं भागधेयं तद्भागधेयम् अतीव समीचीनं व्यञ्जनसन्धिः अस्ति कः अस्ति अजय पाटिलः खादधिकं तुमुन् प्रत्ययः किं भवति अजय पाटिल खादधिकं तुमुन् सर कातुम खादधिकं तुमुन् प्रत्ययः नास्ति खादधिकं तुमुन् खादितुं वेरी गुड खादधिकं त्व प्रत्ययः खादित्वा खादित्वा इति भवति नेक्स्ट शोभन यस सर जीव अधिकं तुमुन् प्रत्ययः जीवितुम जीवितुं समीचीनम् इति भवति तत् इदानीम् अहं पृच्छामि प्रश्ननिर्माणं यस कं पृच्छामि who is ready whom shall I ask okay Sachin प्रश्ननिर्माणं करोतु पुच्छविषाणहीनः मानवः साक्षात् पशुः भवति पुच्छविषाणहीनः इत्यस्य प्रश्ननिर्माणं करोतु पुच्छविषाणहीनः मानवः साक्षात् पशुः भवति कः मानवः साक्षात् पशुः भवति इति वा अशुद्धं who will tell the answer सर कीदृशं कीदृशः that's why I told you मानवः पुच्छविषाणहीनः मानवः साक्षात् पशुः भवति मानवः इत्यस्य विशेषणपदं पुच्छविषाणहीनः so in pullinga कीदृशः स्त्रीलिंगे कीदृशी नपुंसकलिंगे कीदृशम् इति भवति प्रश्ननिर्माणम् अपि समाप्तम्
अनन्तरं शोभन आदित्य यस सर हाँ पशुः तृणं विना न जीवति पशुः तृणं विना न जीवति पशुः प्रश्न निर्माणं करोतु पशुः तृणं विना न जीवति पशुः इत्यस्य प्रश्न निर्माणं यस सर हाँ कः कः इति शुद्धं कः तृणं विना न जीवति उत्तमं न जीवति